सरोरुहाणे स्वैरञ्जनोदिपदङ्ग्रहितार्चनाय श्रीमन्महाजलगिरेश्वर सुप्रभातम् सरां सरसेरः दिव्यगन्धैः आवासितानि मधुराणि सुशीतलानि स्नानाय ते परिवहं च पयां स देवा श्रीमन्महाजलगिरेश्वर सुप्रभातम् पतयः सह सिद्धसाध्याः सर्वे ग्रहाधिपतयश्च सहाजितेयाः त्वत्तर्शनाय मृतिं प्रतिपालयन्ते श्रीमन्महाजलगिरेश्वर सुप्रभातम् भवं मनवरास्तवसान्ध्यकाले दुष्टासुरक्षपणमग्रविनिग्रहं च भक्तावनप्रवणतां च मुदा गृह्णन्ते श्रीमन्महाजलगिरेश्वर सुप्रभातम् क्लेशमवदालयमेत्य भक्त्या सानन्दबाष्पवलकस्तवनामरम्यम् आवर्तयस्तमनभावनया नृसिंहा श्रीमन्महाजलगिरेश्वर सुप्रभातम् वकलभूषण दिव्यसोरे रामानुजोऽयि पदस्तदेकसिन्धुः त्वद्दिव्यमङ्गलगुणानः कीर्तयेते श्रीमन्महाजलगिरेश्वर सुप्रभातम्।